व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। तत्रापि तदस्यास्मिन्निति मतुप् इति सूत्रस्य विषये विचारः प्रवर्तते। अधुना तत्र विचारः भवति यत् तदस्यास्तस्मिन्निति मतुप् इति सूत्रे अस्ति इति प्रयोगस्य आवश्यकता अस्ति न वा, तद्विषये एव अत्र कथितमासीत्। यात् मधुवन्तात् मतुप्रत्ययः न भवति, अतएव तत्र कथमिति चेत् तत्र उक्तमासीत् तत्र अर्थस्य सम्प्राप्ते अतएव उक्तार्थानां प्रयोगः इति विषये एवं रूपेण प्रतिपादितवान्। तत्र भाष्यकारः एकम् आक्षेपम् अपि कथितवान् यत् तर्हि दण्डिमती शाला हस्तिमती उपत्यका एवं प्रयोगः न स्युः। तदा भाष्यकारः एतस्य समाधानं कृतवान्। यतो हि मत्वर्थः द्विविधः, षष्ठ्यर्थत्वेन यः कथ्यते सः अपरः, सप्तम्यन्तत्वेन कथ्यते तदपरः। चेत् षष्ठ्यर्थे मतु वर्तते तर्हि सप्तम्यर्थे पुनः मधुबन्तात् मतु प्रत्ययः भवितुमर्हति। एवमेव सप्तम्यन्तात् मतु प्रत्ययः विहितः, सप्तम्यर्थे मतु प्रत्ययः विहितः, तर्हि षष्ठ्यर्थे मधुबन्तात् अत्र मतु प्रत्ययः भवितुमर्हति। किन्तु षष्ठ्यर्थे विहितः यः मतु प्रत्ययः तस्मात् मधुबन्तात् पुनः षष्ठ्यर्थे मतु प्रत्ययः न भवति। एवं सप्तम्यर्थे विहितः यः मतु प्रत्ययः तस्मात् मधुबन्तात् पुनः सप्तम्यर्थे मतु प्रत्ययः न भवति या मतुवर्थकः प्रत्ययः न भवति। एवं तात्पर्यं वर्तते इत्यस्य। एतस्मिन् विषये पुनः अपि एतत् अत्र अग्रे विचारः चलति। भाष्यकारः आक्षिपति अथ मत्वन्तात् मतुपा भवितव्यं गोमन्तः अस्य सन्ति यवमन्तः अस्य सन्ति। गोमन्तः सन्ति अस्य एवं इति विषये अत्र प्रयोगः अत्र क्रियते। गावः सन्ति येषु ते गोमन्तः, गोमन्ताः ग्रामाः इत्यर्थः। ते गोमन्तः सन्ति अस्य इति विग्रहे अत्र मतु प्रत्ययः कथनीयः, मतुवन्तात् मतु प्रत्ययः कथनीयः इति अत्र एका जिज्ञासा अत्र कृता वर्तते भगवता भाष्यकारेण। तेनैव समाधानमपि दीयते न भवितव्यम्, अत्र न भवितुमर्हति। अर्थात् गोमत इति यः मतुवन्तः शब्दः तस्मात् पुनः मतु प्रत्ययः न भवितुमर्हति। किं कारणं न भवितव्यम्? यस्य गोमन्तः सन्ति गावोऽपि तस्य सन्ति, यस्य गोमन्तः सन्ति गावोऽपि तस्य सन्ति।
तत्र उक्तः गोभिः अभिसंबन्धः फलतः तत्रोक्तः गोभिः अभिसंबन्धे प्रत्ययः इति कृत्वा तद्धितो न भविष्यति यतो हि तस्य अर्थस्य उक्तत्वात् पुनः अभिसंबन्धे प्रत्ययः न भविष्यति कथमिति तत्र तस्य अर्थस्य उक्तत्वात् तर्हि दण्डमती इत्यत्र कथं स्यात् न तर्हि इदानीमपि इदं भवति दण्डिमती शाला हस्तिमती उपत्यका तत्र भवति अर्थान्तरे वृत्तात् अर्थान्तरे वृत्तिर्भविष्यति यदा पूर्वमेव अस्माभिः उक्तमासीत् अर्थान्तरे वृत्तात् अर्थान्तरे वृत्तिर्भवति षष्ठ्यर्थे वा वृत्तं सप्तम्यर्थे वर्तते सप्तम्यर्थे वा वृत्तं षष्ठ्यर्थे वर्तते यद्यपि अयं विषयः पूर्वमपि भाष्यकारेण व्याख्यातः कैघटेनापि सुखीया टिप्पणी कृता व्याख्यानं कृतं वर्तते किन्तु अधुनापि यत्र एवं भाष्यग्रन्थः वर्तते यस्य गोमन्तः सन्ति गावोऽपि तस्य सन्ति अत्र गावोऽपि तस्य सन्ति इति प्रतीकमादाय कैयटः व्याख्याति द्विविधो हि गोभिः सम्बन्धः कथं द्विविधा गोभिः सम्बन्धः तो एकः सम्बन्धः साक्षात् वर्तते एकः सम्बन्धः पारम्पर्येण वर्तते तथा गोमान इत्ययं शब्दः द्विविधमपि सम्बन्धं शब्द प्रवृत्ति निमित्तत्वेन अन्तर्भावयितुं शक्तः तत्र पारम्पर्येण गो सम्बन्धे अभिधित्सिते गोमत् सम्बन्धः अपि आक्षिप्त एव अतः तद्वारकात् गोमत् शब्दादेव तत्र ग्रामादीनां प्रतीतिः स्यात् पुनः अत्र मतु प्रत्ययस्य आवश्यकता नास्ति एवं रूपेण कैयटः व्याख्यातवान् अत्र भाष्यकारः अग्रे कथयति प्रतिपादयति इहापि सप्तम्यर्थे वा वृत्तं षष्ठ्यर्थे वर्तते इहापि सप्तम्यर्थे वृत्तं षष्ठ्यर्थे वर्तते षष्ठ्यर्थे वा वृत्तं सप्तम्यर्थे वर्तते यतो हि गावः सन्ति अस्य गोमन्तः सन्ति अस्मिन् एवं रूपेण गोमन्तः सन्ति अस्मिन् इति गा तत्र एवं रूपेण तत्र विग्रहः क्रियते अतः षष्ठ्यर्थे वा वृत्तं सप्तम्यर्थे वर्तते भगवान् कथयति सप्तम्यर्थे वृत्तं षष्ठ्यर्थे वर्तते षष्ठ्यर्थे वृत्तं सप्तम्यर्थे वर्तते अन्यथा जातीयकः खल्वपि गोभिः अभिसंबन्धे प्रत्ययः अन्यथा जातीयकः तद्वत्ता तो येनैव खलु हेतुना एतद् वाक्यं भवति गोमन्तः अस्य सन्ति यौमन्तः अस्य सन्ति तेनैव हेतुना अत्र वृत्तिरपि प्राप्नोति अर्थात् अत्र मतु प्रत्ययः भवेन्नाम अत्र यः भाष्यग्रन्थः वर्तते येनैव खल्वपि हेतुना एतद् वाक्यं भवति इति विषये अथ च अन्यथा जाति खल्वपि गोभिः अभिसंबन्धे प्रत्ययः इति विषयद्वये कैयटः व्याख्याति अन्यथा जातीयकः खल्वपि गोभिः अभिसंबन्धे प्रत्ययः अन्यथा जातीयकः तद्वत्ता इति विषये कैयटः कथयति अभिसंबन्धे प्रत्ययः अवगमः इत्यर्थः अर्थात् संबन्धे प्रत्ययस्य ज्ञानं भवति गावः सन्ति अस्य अर्थात गो संबंधिमान अयम देवदत्तादिः एवं रूपेण प्रतीतिः जायते संबंधस्य तो गोमान इत्युक्ते साक्षात् गोभिः संबंधः प्रतीयते गोमत् संबंधेपि गो संबंधः न अवश्यं भावी यदा अत्र कश्चन एवं भूतः जनः यस्य पार्श्वसेवकत्वेन वर्तते
स च गोमान् वर्तते। तो गोमान् यस्य स्वामी वर्तते, न क्षम्यतां, तत्र गोमान् यः वर्तते तस्य स्वामी यः वर्तते कश्चन अन्यः, किं सः गोमान् वक्तुं शक्यते? गोमान् इति व्यवहारः तस्य कृते भवितुमर्हति। गौः अस्ति अस्य इति गोमान्, गोमान् अस्ति अस्य सेवकत्वेन वर्तते, सोऽपि गोमान् न भवितुमर्हति। अतएव अत्र कथयति कैयटः, गोमान् इत्युक्ते साक्षात् गोभिः सम्बन्धः प्रतीयते, गोमत् सम्बन्धेऽपि गो सम्बन्धः भवति इति अवश्यं नास्ति। गोमत् सम्बन्धेऽपि गो सम्बन्धः परम्परया गो सम्बन्धः भवति इति आवश्यकं नास्ति। चेत् सोऽपि तत्र गोस्वामी कथञ्चित् भवति, तदा तत्र गोमत् सम्बन्धत्व गो सम्बन्धत्वं तत्र आगतुम् अर्हति, परन्तु एवं न हि गोमत् स्वामिना गोस्वामिना भाव्यम् इति नियमः वर्तते। स्पष्टतया व्याख्यानं कृतवान् कैयटः। एवमेव येनैव खल्वपि हेतुना इति यत् कथनं वर्तते, भाष्यशतस्य विषये व्याख्यानं भवति कैयटस्य। वृत्तिवाक्ययोः तुल्यार्थत्वात् वृत्तेर्वाक्यस्य अभावः स्यात् वाक्यवद् वा वृत्तिप्रसङ्गः। तात्पर्यं किमस्ति एतस्य कैयटग्रन्थस्य? तात्पर्यमस्ति यत् वृत्त्यर्थावबोधकं वाक्यं विग्रहः, वृत्त्यर्थावबोधकं वाक्यं विग्रहः भवति। तो यादृश तत्र विग्रहवाक्यं यद् वर्तते तद्वाक्यं यम् अर्थं कथयति तमेव अर्थं वृत्तिविशिष्टः शब्दः कथयति। अर्थात् गावः सन्ति अस्य इति विग्रहवाक्यं, गोमान् इति शब्दस्य स एव अर्थः। गोमन्त गावः सन्ति अस्य इत्यस्यैव अर्थस्य बोधकः गोमान् इति भवति। गो सम्बन्धिमान् इत्यर्थः। गोनिष्ठ सत्व निरूपित तत्र स्वामित्ववान् देवदत्तादि इति तस्य अर्थः भवति। तो वृत्तिवाक्योः तुल्यार्थत्वाद् वृत्तेर्वाक्यस्य अभावः, यदा वृत्तिर्नास्ति तर्हि वाक्यमपि नास्ति। वाक्यवद् वृत्तिप्रसङ्गः, अर्थात् वाक्यार्थावबोधक स्वरूपमेव वृत्तस्य भवति, अर्थात् वृत्तिप्राप्तस्य शब्दस्य भवति इत्यर्थः। तस्मान् मत्वर्थीयात् मतवादेः प्रतिषेधः वक्तव्यः। अतः भिन्नार्थ समानार्थकः यः शब्दः वर्तते तस्मात् समानार्थे एव मतु प्रत्ययः न भवति, भिन्नार्थे तु भवति इत्यर्थः। यदा दण्डिमती शाला इत्यत्र दण्डः अस्ति अस्य इति दण्डी, दण्डिनः सन्ति अस्मिन् अस्याम् इति दण्डिमती, एवं रूपेण तु भवितुमर्हति। किन्तु दण्डिमन्तः सन्ति अस्य इति विषये दण्डी मान देवदत्तः इति न भवितुमर्हति। दण्डिमती शाला इति भवितुमर्हति, अर्थस्य भेदात् इत्यर्थः। अतएव अत्र भाष्यकारः कहति तं चापि पुरतः समानवृत्तौ स्वरूपः इति वक्तव्यं भवति हि दण्डिमती शाला हस्तिमती उपत्यका, एवं अत्र समानवृत्तौ तु स्वरूपः। अतएव एतद्वार्तिकं वर्तते शैशिकान् मतुवर्थीयात् शैशिको मतुवर्थिकः स्वरूपः प्रत्ययः नेष्टः सन्नन्तान् न सनिष्यते। तत्रापि स्वरूपः प्रत्ययः न भवति, अर्थात् मतुवन्तात् इन्नन्तात् अत इनिठनौ इन्नन्तात् ठन्नन्तात् तत्र मतु प्रत्ययः भवति, यतोहि स्वरूपः प्रत्ययः नास्ति। अतएव दण्डिमती इति भवति। गोमत इति शब्दात् पुनः मतु प्रत्ययः न भवति। इनि प्रत्ययस्य ठन् प्रत्ययस्य प्राप्तिरेव नास्ति अदन्तत्वात्
विहितत्वात् तयोः प्रत्यययोः। तो शैषिकान् मतुवर्थिया शैषिकः मतुवर्थिकः स्वरूपः प्रत्ययः नेष्टः एवमेव सन्नन्तान् न सनिष्यते। सन्नन्तान् न सनिष्यते इत्यस्य किं तात्पर्यम्? अर्थात इच्छा सन्नन्तात् इच्छा सन्नन्तात् इच्छा सन् प्रत्ययः न भवति, किन्तु यः यत्र स्वार्थिके सन् प्रत्ययः वर्तते तस्मात् भवितुम् अर्हति एवं तात्पर्यं वर्तते। अतएव स्वरूपः। एतस्य व्याख्यानमपि कैयटः सम्यक्तया विदधाति। सः कथयति केवलं मत्पन्तात् मतुपनेष्यते यावता ठन्नन्तात् इन ठनौ अपि नेष्यते एवं ठन्नन्तात् ठन प्रत्ययः इन प्रत्यय उपनेष्यते इति सामान्येन कथितम्। सामान्येन प्रतिषेधं विधाय विशेष प्रतिपादन कथयति तम चापि वृत्ता समान वृत्तौ स्वरूपः इति वक्तव्यम् इति कर्तव्यमर्थे। समाने प्रत्ययार्थे षष्ठ्यर्थे वृत्तं षष्ठ्यर्थे न वर्तते, सप्तम्यर्थे वृत्तं सप्तम्यर्थे न वर्तते, तेन सप्तम्यां च न तौ स्मृतौ इति कथनम् अन्यत्र वर्तते। एवं षष्ठ्यर्थे इनिठनोः विधानात् समानवृत्तित्वात् द्विरूपः इनिठन्नन्तात् न भवति। दण्डिका अस्य सन्ति अत्र न भवितुमर्हति। तथा भिन्न वृत्तौ अपि स्वरूपः प्रत्ययः न भवति। यवन्तः ग्रामः अस्य अत्र न भवितुमर्हति। अथ हस्तिमान् राजा इति समान वृत्तित्वात् अत्र प्रत्ययः कथं भवति तर्हि प्रश्नः जायते। उच्यते हस्ति शब्दस्य जाति शब्दत्वात् न सम्बन्धः। हस्ति शब्दः जाति विशेषस्य वाचकः भवति, गजस्य वाचकः वर्तते। अतः हस्ति शब्दः यद्यपि हस्त शब्दात् हस्ति तत्र इनिठनौ प्रत्ययौ अत्र भवतः अतिनिठनौ सूत्रेण। अतः हस्ति इति शब्दः मतवन्तः वर्तते, तर्हि हस्तिमान् इति कथं भवति? हस्तः अस्ति अस्य इति हस्ति, हस्ति अस्ति अस्य इति हस्तिमान्। षष्ठ्यर्थे अत्रापि प्रत्ययः उभौ प्रत्ययौ इनि प्रत्ययः षष्ठ्यर्थे एवमेव मतु प्रत्ययः षष्ठ्यर्थे। तर्हि अत्र हस्ति शब्दस्य शब्दात् कथम् अत्र प्रत्ययः वर्तते? षष्ठ्यर्थे प्रत्ययः वर्तते, इनि प्रत्ययोपि षष्ठ्यर्थे वर्तते, मतु प्रत्ययोपि षष्ठ्यर्थे वर्तते। भवान् कथयति समानार्थे प्रत्ययः न भवति, तर्हि हस्तिमान् राजा अत्र इति कथम् अत्र भवितुम् अर्हति प्रत्ययः? उच्यते हस्ति शब्दस्य जाति शब्दत्वात्। हस्ति शब्दः सामान्य रूपेण तथा मतु प्रत्ययन्तः भवति, किन्तु तत्र जाति विशेष वाचकः भवति। केवलं सम्बन्धस्य हस्ति सम्बन्ध विशिष्टः इति इत्यस्य वाचकः नास्ति, अस्मादेव तत्र भवितुम् अर्हति। हस्ति शब्दस्य जाति शब्दत्वात् न सम्बन्धः प्रवृत्ति निमित्तम् इत्यदोषः। अतएव अहस्ति इति कृते मत्वर्थीये नय समासः क्रियते, बहुव्रीहि न भवति। न हस्ति इति अहस्ति इति क्रियते। अविद्यमानः हस्तः अस्य एवं रूपेण तत्र विग्रहः न क्रियते। नै अहस्त इत्युक्ते जात्युपर्युदास प्रतीतिः। अहस्ता इत्युक्ते जाति पर्युदासस्य प्रतीतिर्न भवति इत्यर्थः। यत्र तु समानार्थत्वं तत्र बहुव्रीहिरेव भवति, यथा अगुः अनश्वः। अत्र बहुव्रीहिः अविद्यमानाः गावः यस्य स अगुः, अविद्यमानाः अश्वाः यस्य स अनश्वः। अत्र बहुव्रीहिः भवति। अत्र मतु प्रत्ययः न भवति, न तु अगोमान् अनश्वान् इति प्रयोगः नैव जायते, बहुव्रीहिरेव भवति। यत्रापि मत्वर्थीयेन अर्थप्रतीतिः तत्रापि तदन्तेन नय समासः, यथा अदण्डी अपुच्छी अवाग्मी इति भवति। यद् मत्वर्थीयेन अर्थप्रतीतिः यत्रापि मत्वर्थीयेन अर्थप्रतीतिः अर्थविशेषप्रतीतिः भवति। यथा दण्डी इत्यनेन अर्थविशेषः दण्डधार दण्डसम्बन्धवान् इत्यर्थः एवं प्रतीतिर्भवति। एवं पुच्छसम्बन्धवान् वाग्मित्व संबंधवान वाक् संबंधवान
तत्र दण्डी पुच्छी वाग्मी इति रूपं भवति, तत्र नय समासः भवितुमर्हति। अतएव अत्र कथयति कैयटः यत्रापि मत्वर्थीयेन अर्थविशेषप्रतीतिः तत्र तदन्तेन नय समासः भवति। तदन्तेन नाम मतुवर्थन्तेन, मतुवर्थक प्रत्ययान्तेन इति वक्तुं शक्यते। दण्डपुच्छ संयोग निषेधस्य सम्यक् भाषित्व निषेधस्य बहुव्रीहे अनवगमात्। यतो बहुव्रीहि समासेन तस्य अर्थस्य यथा तत्र अत्र दण्डपुच्छ संयोग निषेधस्य अत्र तत् बहुव्रीहि समासेन न भवितुमर्हति। अत्र शैशिकान् मतुवर्थीयात् इत्यस्य व्याख्यानं विदधाति कैयटः। शैशिकः स्वरूपः प्रत्ययः न भवति, विरूपस्प्रत्ययस्तु भवितुमर्हति। शालायां भवः शालीयः घटः तत्र भवः तस्येदम् इति छान्तः छ प्रत्ययान्तात् छ प्रत्ययः पुनः न भवति, विरूपस्तु भवति। यथा आहिच्छत्रे भवम् आहिच्छत्रः तत्र भवः आहिच्छत्रियः, एवं रूपेण अत्र भिन्नः प्रत्ययः भवितुमर्हति। एवं मतुवर्थीयात् मतुवर्थीयः स्वरूपः प्रत्ययः न भवति। यथा यवमान अस्ति इति मतुवन्तात् मतु प्रत्ययः न भवति। समानवृत्तौ श्लोकानुरोधात् नोक्तमेव, पूर्वमेव विषयः प्रविभक्तः। अतः अत्र इन प्रत्ययान्तात् दण्डी शब्दात् एवं दण्डिक शब्दात् अत्र मतु प्रत्ययः भवितुमर्हति। सन्नन्तान् न सनिष्यते इत्यस्य तात्पर्यं वदति कैयटः। स्वरूपः इति अपेक्षते, सारूप्यम् अत्र अव्यभिचारात् तेन समानत्वं लक्ष्यते, तच्चार्थो कृतं समानत्वं। तेन इच्छा सन्नन्तात् इच्छा सन्न भवति, अर्थान्तराभिधायनस्तु भवत्येव। यथा जुगुप्सिषते अत्र गुपूर्वक्षणे धातोः अत्र गुप्तिचिद्भ्यः सन् इति सूत्रेण अत्र स्वार्थे सन् प्रत्ययः भवति। तस्मात् जुगुप्सितम् इच्छति इति विग्रहे तत्र स्वार्थिक सन्नन्तात् अत्र इच्छार्थे सन् भवति। अतः अर्थ साम्यम अत्र स्वरूप साम्यम नास्ति, अतः अर्थ साम्यम वैरूप्यम वर्तते सन् विषये। किन्तु अन्यत्र शैक्षिक विषये मधु विषये तत्र प्रत्यय स्वरूप भिन्नता तत्र ग्राह्य इत्यर्थः। एवं अत्र व्याख्यानं कैयटः कृतवान्। अतएव जुगुप्सिषते मीमांसिषते इति रूपं जायते। अग्रे तावत् भाष्यकारः पुनः विचारयति किं पुनः इमे मतु प्रभृतयः सन्मात्रे भवन्ति। एते इमे मतु प्रभृतयः इत्यर्थः अत्र एते मतु प्रभृतयः इत्युक्ते शैशिकान् मतुवर्थीयात् शैशिको मतुवर्थिकः स्वरूपः प्रत्ययो न सन्नतान् सनिष्यते इति विषये अत्र प्रश्नः भवति। किं पुनः इमे मतु प्रभृतयः प्रत्ययाः सन्मात्रे एते भवन्ति वा न वा भवन्ति इति प्रश्नः भवति। भाष्यकारः कथयति एवं भवितुमर्हति। कैयटः एतस्य विषये कथयति विशेष अनुपदानात् सन्मात्रस्य सर्वत्र अनिष्ट प्रसंगात्। यतो हि विशेष कथनं नास्ति, तो सन्मात्रस्य सर्वत्र अनिष्ट प्रसंगात् अत्र प्रश्नः वर्तते। तस्य विशेषानुपादानात् इत्यस्य अर्थं वदति नागेशः कथयति विशेषानुपदानात् सर्वत्र च अनिष्टत्वात्। यत्र विशेषस्य ग्रहणं नास्ति तत्र सर्वत्र अनिष्टता वर्तते। तो विशेषानुपादानात् सन्मात्रस्य सर्वत्र इति तत्र पाठः एवं भूतः करणीयः। तेन अत्र एवं भवितुमर्हति तत्र भवितुमर्हति। यत्र इमे मतु प्रभृतयः सन्मात्रे भवन्ति किं पुनः
एवं भवितुमर्हति इति भाष्यकारः कथयति। अग्रे प्रतिपादयति च मतु प्रभृतया सन्मात्रे इच्चेत अतिप्रसंगः। चेत् सन्मात्रे एते मतु प्रभृतया प्रत्ययः स्युः तर्हि अतिप्रसंगा नाम अतिव्याप्तिः स्यात्। कथं? व्रीहिः अस्य यवः अस्य अस्ति इत्यस्य प्रयोगः नास्ति। व्रीहिः अस्य यवः अस्य अत्रापि प्राप्नुयात्, इह प्राप्नोति। तर्हि किं करणीयम्? तर्हि भाष्यकारः कथयति अत्रापि यद्यपि एतत् भाष्यम् अग्रे यद् वर्तते तद् भाष्यं सिद्धान्तभाष्यं नास्ति, एकदेशी भाष्यम् अस्ति। तो तस्मात् भूमादिग्रहणं कर्तव्यं, भूमा प्रभृतीनां ग्रहणं करणीयं भवति। भूम प्रभृतीनां अत्र कैयटः कथयति यद्यपि त्रिप्रभृतिषु बहुत्वं व्यवस्थितं, त्रिप्रभृतिषु अर्थात् यत्र संख्या त्रयः इति संख्या यत्र अभिमता भवति तत्र बहुत्वं व्यवस्थितं वर्तते, बहुवचनस्य ही प्रयोगः वर्तते। तथापि अभिधानम् आश्रयणीयम्। तो अत्र बहुवचनं कथं नास्ति, अत्र भूमादिग्रहणं कर्तव्यं, भूमादीनां ग्रहणं कर्तव्यम् एव रूपेण तत्र स्वरूपं वर्तते। तथापि अभिधानम् आश्रयणीयम्। न हि यस्य त्रयः यवाः सन्ति इति यौवान् उच्यते। अर्थात् अत्र इह प्राप्नोतु व्रीहिः अस्य यवः अस्य। तो व्रीहिः इत्युक्ते एकः व्रीहिः एकः अवः यवः इति न विवक्षितः तत्र वर्तते। अभी तु अत्र व्रीहिराशिः यवराशिः अत्र विवक्षितः, अर्थात् अत्र एकवचनम् अत्र अतएव वर्तते। अतएव उच्यते अत्र यद्यपि त्रिप्रभृतिषु बहुत्वं व्यवस्थितं तथापि अभिधानम् आश्रयणीयम्। न यस्य त्रयः यवाः सन्ति स यौवान् इत्युच्यते, एवं नास्ति। तत्र राशिः विवक्षितः वर्तते इति तात्पर्यम्। अतः अभिधानम् आश्रयणीयम्। अर्थात् एव इति एकवचनेन यस्य अभिधानं भवति तस्य ग्रहणं करणीयं। कस्य ग्रहणं भवति? यवराशेः व्रीहिराशेः ग्रहणं भवति। अतः राशिः अत्र गृह्यते। व्रीहि अस्य अर्थात् व्रीहिराशिः, यवः अस्य अर्थात् यवराशिः। प्रभूतमात्रेण यस्य पार्श्वे यवः भवति यस्य पार्श्वे व्रीहिः भवति तस्य ग्रहणम् अत्र वर्तते निरूपणे। एतैव न यस्य त्रयः यवाः स यौवान् भवति एवं न प्रयोगः जायते। अत्र यः भाष्यकारस्य कथनं तस्मात् भूमादिग्रहणं कर्तव्यं, तर्हि इमे भूमादयः के सन्ति, कथं भूताः वर्तन्ते, कुत्र च तेषां प्रयोगः भवति इति विषये जिज्ञासा जायते। के पुनः भूमादयः? अत्र भाष्यकारः तान् सर्वान् भूमादीन् प्रस्तौति। भूम निंदा प्रशंसासु नित्ययोगेति शायने संबंधेस्ति विवक्षायां भवन्ति मतुपादयः। अत्र अयं श्लोकः पूर्वमस्माभिः तत्र काशिका ग्रंथ व्याख्यान समये व्याख्यातः वर्तते। अत्र भूम इति शब्दस्य अर्थः भवति बहूनां भावः। यद् वस्तु बहु भवति तस्मिन् बहुत्वार्थ प्रतिपादन विषये यत्र मतु प्रत्ययः वर्तते तस्य मतुपः अर्थः भवति भूम इति। भूमन् इति शब्दः वर्तते सम्यक्तया। तस्य भूमा भूमानो भूमानः एवं रूपं तस्य भवति। भूमि इति शब्दः नास्ति। केचन भूमि निंदा प्रशंसा इत्यपि वदन्ति, तथा नास्ति। भूम निंदा प्रशंसा इत्यत्र भूमन् इति नान्तः शब्दः वर्तते। भूमा भूमानो भूमानः भूमानो भूमानो भूम्नः इति रूपम् एतस्य वर्तते। तो भूम्नि यथा अस्माभिः उक्तम् आसीत् अत्र बहूनां भावः भूमः कथ्यते। तो भूम्नि अर्थे प्रयोगः भवति
गोवानिति यौवानिति गावः सन्ति अस्य अर्थात भूयस्यः गावः यस्य सन्ति यवाः सन्ति अस्य भूयांसः यवाः यस्य पार्श्वे वर्तन्ते स एव गोमान् यवमान् इत्युच्यते। अतः भूमार्थे वर्तते। निन्दार्थे अत्र प्रयोगः वर्तते ककुदावर्ती संखादकी इति प्रयोगः अत्र वर्तते। अर्थात ककुदावर्ती ककुदावर्ती इत्यस्य यस्य ककुत् तत्र उत्थितः वर्तते ककुदावर्तिनि वर्ति इति वर्तते अधिकः वर्तते ककुदं वर्तयति ककुदावर्ती इति। एवं संखादकी अधिकं यः खादयति तस्य कृते निन्दार्थे अत्र वर्तते। एवं कश्चन एवं भूतः जनः यदा चलति तस्य पृष्ठभागे तत्र कंठस्थ कंठ तत्र पृष्ठभागे तत्र एकः अस्ति विशेषः उन्नतः यदा भवति तदा ककुदावर्ती इति उच्यते तस्य कृते। निन्दार्थे अत्र प्रत्ययः भवति इनि प्रत्ययः ककुदावर्त इत्यस्मात्। संखादिकी इत्यत्रापि तथैव वर्तते। प्रशंसायां रूपवान् रूपम् अस्ति अस्य रूपान् इत्युक्ते सुरूपवान् इति उच्यते। एवमेव वर्णवान् उत्तमः वर्णः यस्य इति उत्तम वर्ण विषये वर्णवान् इति वर्तते। नित्ययोगे यस्य नित्यः सम्बन्धः भवति न कदाचित् सम्बन्धिनं विहाय तिष्ठति। यथा वटवृक्षः मधुकवृक्षः एते क्षीरिणः सन्ति सर्वदैव तत्र क्षीरं वर्तते। यस्य शाखादि तोटनं पत्रादि तोटनं क्रियते तदा क्षीरं निस्सरति। तो क्षीरं नित्यं वर्तते येषु एवं भूता ये वृक्षाः ते क्षीरिणः वृक्षाः कथ्यन्ते। एवमेव कण्टकिनः नित्यं कण्टकसंयोगः येषु वर्तते ते कण्टकिनः वर्तन्ते। अत्र क्षीरशब्दात् कण्टकशब्दात् अतिनिठनौ इति सूत्रेण अत्र इनि प्रत्ययः तेन क्षीरिणः वृक्षाः कण्टकिनो वृक्षाः इति भवति। एवमेव अतिशायने अर्थे उदरिणी कन्या यस्याः कन्यायाः उदरं वृद्धं वर्तते तत् उदरिणी कन्या अतिशय अर्थ अतिशयः उदरं यस्याः सा उदरिणी यस्याः अस्ति सा उदरिणी कन्या। अत्रापि निठनौ इति प्रत्ययः ऋण्यभङ्गी इति सूत्रेण अत्र ङि प्रत्ययः। संसर्गे सम्बन्धत्वेन तथा भवति। यथा दण्डी छत्री इति दण्डः अस्ति अस्य छत्रम् अस्ति अस्य दण्डी छत्री इति भवति। अत्र संसर्गे अर्थे अत्र मतुवार्थक प्रत्ययः वर्तते। तो एवं एतेषु अर्थेषु अत्र मतु प्रत्ययः भवति। अतः तेषु अर्थेषु मतु प्रत्ययः भवति। तो ये अर्थाः यत्र यत्र अवभासन्ते तत्र मतु प्रत्ययः भवति यत्र न भासन्ते तत्र मतु प्रत्ययः न भवति इति पूर्वपक्षिणा उपस्थापितम्। भाष्यकारः कथयति भवतु नाम भवतः प्रतिपादनम् अतीव शोभनं वर्तते। किं तर्हि तदस्यास्तस्मिन्निति मतुविति सूत्रे भूमादीनाम् अर्थात् भूमो निन्दा प्रशंसासु नित्योगेति शाने सम्बन्धेस्ति विवक्षायां भवन्ति मतुवादयः। अयं श्लोकः पठनीयो वा तथा निर्दिष्टेभ्यो वा भाष्यकारः कथयति तत्तर्हि भूमादिग्रहणं कर्तव्यं। भाष्यकारः कथयति न कर्तव्यं। तर्हि कथं ज्ञानं स्यात् एतेषां कस्मान्न भवति व्रीहिरस्य यवः अस्य व्रीहिमान् यवमान् इति प्रतीति कथं स्यात्। भाष्यकारः कथयति उक्तं वा अयं विचारः पूर्वमेव कथितः वर्तते।
किं कथितं वर्तते तत्र पूर्वं प्रश्नोऽपि जायते। अर्थात यदा एवं भूताः प्रयोगाः क्वचित् प्रयुक्ताः भवन्ति तदा तेषाम् अभित्र तेषां व्युत्पत्तिः करणीया स्यात्। किन्तु एवं भूताः प्रयोगाः न दृश्यन्ते इति कृत्वा व्रीहिः अस्य अस्ति अस्य यवः अस्ति अस्य अत्र बहुत्व विवक्षाभावात् अत्र न भवितुमर्हति। किमुक्तम् अनभिधानात् इत्युक्तम् इति करणः खल्वपि क्रियते ततश्चेद् विवक्षा भूमाद् युक्तस्य च विवक्षा इति करणः खल्वपि क्रियते इति करणं क्रियते तस्मात् तत्र ततस्य तस्मिन् इति मत इति करणं वर्तते। इति करणः खल्वपि क्रियते ततश्चेद् विवक्षा तथा विवक्षा वर्तते तदा भूमादि युक्तस्यापि युक्तस्यैव विवक्षा स्यात्। यथा गोमान् यवमान् भूमादि युक्तस्यैव सत्ता कथते न कस्यचित् यवः नास्ति एवं रूपेण उच्यते। अर्थात् स्वयमेव तत्र सः अर्थः प्रतीयते। तम अर्थम पूर्वं ज्ञात्वा एवं प्रयोगः न क्रियते। एवं संखादिकी ककुतवर्ती निंदा युक्तस्यैव सत्ता कथते न कश्चित् संखादिकी अत्र नित्ययुक्तस्यैव अयं प्रयोगः भवति तद्भिन्नस्य कुत्रापि न भवति। तत्र अर्थात् तत्र यः कश्चन एवं भूतः ककुदावर्ती वर्तते यः संखादिकी वर्तते तस्य कृते सः शब्दः न प्रयुज्यते अभी तो यस्य नास्ति तस्य कृते निंदया तथा प्रयोगः जायते। रूपान् वर्णवान् इति प्रशंसा युक्तस्यैव सत्ता कथ्यते न कश्चित् विरूपस्य कृते रूपवान् इति प्रयोगः जायते। एवं क्षीरणो वृक्षः कंडिको वृक्षः इति नित्ययुक्तस्यैव सत्ता कथ्यते न कस्यचित् क्षीरं नास्ति तत्रापि अयं प्रयोगः स्यात्। एवं उदरणी कन्या इति अतिशान् युक्तस्यैव सत्ता कथ्यते न कस्यचित् उदरं नास्ति तस्य कृतेपि उदरणी कन्या इति भवति। दंडी छत्री इति संसार युक्तस्यैव सत्ता कथ्यते यः दंडं धारयति तस्य कृते दंडी या छत्रं धारयति तस्य कृते छत्री कथ्यते यस्य पार्श्वे दंडः नास्ति सोऽपि दंडी इति पदेन नाभिधीयते। एवं यावतीभिः खल्वपि गोभिः वाहदोह प्रसवाः कल्पन्ते तावतीषु सत्ता कथ्यते कस्यचित् चतुर्षिभिः कल्पन्ते कश्चित् शतेनापि प्रकल्पन्ते। अतः एवं भूतः यादृशः प्रयोगः अत्र वर्तते तादृशं तं प्रयोगमादायैव सा तत्र मतुप्रत्ययस्य मतुवार्थकस्य अन्यस्य प्रत्ययस्य वा तत्र सत्ता भवति भिन्न विषये न भवति इत्यर्थः इति आयाति। यावती खल्भिः गोभिः वाहदोह प्रसवाः कल्पन्ते तावती सत्ता कथ्यते कस्यचित् चतुर्षिभिः कल्पन्ते कश्चित् शतेनापि न प्रकल्पन्ते उभयोऽपि तादृशः प्रयोगः वर्तते। सन्मात्रे चर्षि दर्शनात् तत्र सन्मात्रे अर्थात् सत्ता मात्रे पुनः ऋषि दर्शयति मतु प्रत्ययम् यवमतिभिः अद्भिः यूपं प्रोक्षति यवमतिभिः अद्भिः यूपं प्रोक्षति इति प्रयोगः ऋषेः वर्तते क्वचित्। अर्थात् यादृशं जलं यस्मिन् जले यवाः सन्ति तज्जलं यवमज्जलं भवति। तत्र अपशब्दः नित्यस्त्रीलिङ्गः अतएव यवमतिभिः अद्भिः बहुवचनान्तश्च इति अत्र प्रोक्तं वर्तते। तो एवं संस्कारस्य अदृष्टत्वात् जातिमात्र सम्बन्धः अत्र विवक्षितः वर्तते। एवमेव अग्रे तावत् भिन्नः विचारः जायते। एवं भूतः विचारः तोत्र संजातः कुत्र मतु करणीयः कुत्र न वा करणीयः मतुवाद मतु प्रत्ययः भवति न वा भवति एते भूम निंदा प्रश्न शासन इत्योगित्सान् एते आवश्यकाः वा न वा आवश्यकाः इति सर्वोऽपि विचारः सम्यक्तया अत्र भगवता भाष्यकारेण विहितः। अधुना उच्यते तत्र ये गुणवाचकाः शब्दाः वर्तन्ते तत्र मतु प्रत्ययः भवति किन्तु स मतु श्रूयते न वा श्रूयते इति विषये विचारः। अत्र वार्तिकं वर्तते गुणवचनेभ्यो मतुपः लुक्
गुणवाचकाः ये शब्दाः सन्ति तेभ्यः विहितः यः मतु प्रत्ययः तस्य लुक् वक्तव्यः। शुक्लः शुक्लं रूपम् अस्ति अस्य इति विग्रहे अत्र मतु प्रत्ययः भवति। तस्मिन् इति मतु इति सूत्रेण गुणवचनेभ्यो मतुपः लुक् इति वार्तिकेन तस्य लुक् भवति। तेन शुक्लः पटः, कृष्णः पटः, कृष्णा शाटी एवं रूपेण तत्र व्यवहारः भवति। अतएव अत्र कैयटः कथयति शुक्लादयः एव अभिन्न रूपाः गुणे तदवति च द्रव्ये वर्तमानाः गृह्यन्ते न तु रूपादयः सर्वदा गुणमात्रवाचिनः भवन्ति। शुक्लादि विषये एवं तादृशं कथनं वर्तते। नागार्जुन भट्टोपि तथैव कहते गुणे तदवति च द्रव्ये ये लोके अभिन्न रूपाः समान रूपाः वर्तमानाः दृश्यन्ते शुक्ला प्रवृत्तयः तेषां विषये एव अत्र गुणत्वेन व्यवहारः भवति, अन्येषां कृते नास्ति इत्यर्थः। कथम एतत् सिद्धं स्यात्? भाष्यकारः कथयति अव्यतिरेकात् सिद्धम्। न गुणः गुणिनं व्यभिचरति, न कदाचित् गुणः गुणिनं व्यभिचरति, अर्थात् सदैव सः गुणः तत्र तिष्ठति। गुणगुणिनोः सोऽयमित्यभिसम्बन्धात् अभेदाध्यवसायात् उत्पत्तिरेव मतुपः नास्ति, अर्थात मतुपः उत्पत्तिर्न भवति। गुणगुणिनोः जाति तद्वतोरिव युत सिद्ध्यभावात् सोऽयम् इत्यभेदात् सम्बन्धः इति अत्र विचारते। अर्थात व्यतिरेकात् सिद्धं न गुणः गुणिनं व्यभिचरति इति कृत्वा अत्र गुणवचनेभ्यः मतुपः लुक् यः भवतः कथनमस्ति तत् आवश्यकं नास्ति इत्यर्थः। अन्ये व्यतिरेकात् सिद्धमिति चेत् दृष्टो व्यतिरेकः इति अपरं वार्तिकं वर्तते। अव्यतिरेकात् सिद्धमिति चेत् दृश्यते व्यतिरेकः, व्यतिरेकोऽपि दृश्यते। तद् यथा पटश्च शुक्लः इत्यपि दृश्यते, अयमपि प्रयोगः प्राप्यते। अत्र कैयटः कथयति जातिः उत्पत्ति प्रवृत्त्या विनाशात् द्रव्यं न जहाति। जातिः उत्पत्ति प्रवृत्त्या विनाशात् द्रव्यं न जहाति तदात्मैव प्रतीयते। यथा जाति उत्पत्ति प्रवृत्त्या यदा द्रव्यस्य यदा उत्पत्ति तस्मादेव कालात् सा जातिः द्रव्यं न जहाति न त्यजति तदात्मैव प्रतीयते, तदात्मरूपेण प्रतीयते। शब्देन चाभिधीयते गोः शावलेयः न तु शावलेयस्य गौः इति प्रतीयते। गुणाः पुनः उपायिनः अपायिनश्च कदाचित् भवन्ति कदाचित् न भवति। द्रव्यभेदात् प्रतीयन्ते शब्देन च अभिधीयन्ते। यथा पटश्च शुक्लः अत्र अभेद विवक्षायाः सद्भावात् मतुपः श्रवणं स्यात्, तत्र लुक् भवति। एवं रूपेण अत्र कैयटः प्रतिपादयति। अग्रे तावत् वार्तिकं वर्तते तथा च लिंगवचन सिद्धिः एवं च कृत्वा लिंगवचनानि सिद्धानि भवन्ति। शुक्लं वस्त्रं शुक्ला शाटी शुक्लः कम्बलः शुक्लौ कम्बलौ शुक्लाः कम्बलाः एवं रूपेण भवति। यदसौ तत्र गुणः द्रव्यं श्रितो भवति। फलतः गुणस्य यल्लिंगं गुणस्य यद्वचनं क्षमतां तत्र द्रव्यं श्रितो भवति। तो द्रव्यस्य यल्लिंगं यद्वचनं तद्गुणस्यापि भवति। तो यस्मात् द्रव्ये वर्तमानः शुक्लादयः यौगिकाः वर्तन्ते न तु वर्णपञ्चालादिवद् रूढशब्दाः वर्तन्ते। अतः द्रव्यगतं यादृशं लिंगं यादृशी संख्या तमेव लिंगं तदेव लिंगं तामेव संख्यां ते आश्रयन्ति। रूढित्वे तु नियतलिंग संख्या क्या स्युः इति तत्र एवं रूपेण तदस्यास्तस्मिन् इति सूत्रस्य भूयान् तर्कसंगतश्च विचारः भगवता भाष्यकारेण विहितः। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।